ध्याये सर्वविघ्नोपशान्तये यस्य त्वरदवक्त्रात्या पारिषत्या परक्षदं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये व्यासं वसिष्ठनप्तारं सत्ये पौत्रमकल्मषं पराशरात्मजं वन्दे सुखदातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अधिकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण भावनानि च सर्वशः युधिष्ठिरसान्तनवं पुनरेवाभिभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वा पेगम्बरायणं स्तुवन्तकं कमर्चन्तं प्राप्नुयुर्मानवा शुभं गोधर्मः सर्वधर्माणां भवतः परमो मदः इन्द्रकन्मुच्यते जन्म संसारबन्धनात् श्रीभीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोऽधिकः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यं च यजमानस्त्वमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिवो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एषमेकनरधर्माणां धर्मोऽधिकतमो मदः यद्भक्त्या पुण्डरीकाक्षं स्तवे रचे नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं कैवलं देवतानां च भूतानां यो येऽविदा यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपदे विष्णोर्नाम सहस्रं मे शृणु भावभयावहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिपरिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देवो भगवान् देवकीसुतः अमृतां शुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्तिर्देवि नियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् महामन्त्रस्य श्रीवेदव्यासो भगवान् अनुष्ठुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्भवो भानुरिति बीजं देवकीनन्दन स्रष्टेति शक्तिः उद्भवरक्षोभनो देव इति परमो मन्त्रः शङ्खवृन्नन्दकी चक्रीति कीलकं शार्गदन्वा गदाधर इत्यस्त्रं रदाङ्गवाणि रक्षोभ्यैति नेत्रं त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति विद्वत्तः श्रीरूपरूप इति ध्यानं श्रीमहाविष्णुकीर्त्यर्थे समस्तलोकजनेति ध्यानं श्रीरोरन्वत्प्रदेशे सुषिमणिरसंसैकते मौक्तिकानां माला क्लुप्ता सहस्रस्फटिकमणिवैर्मौक्तिकैर्मणिलाङ्गद शुभ्रैरभ्रैरभ्रैरुपरिजस्येनुक्तपीयूषवर्षैः आनन्दीन पुनीयादरिनडिन कदा शङ्खबाणेर्मुहुन्तः भूभालो यस्य नाभिर्यतसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्यौर्मुखमपि कर्मं यस्य वास्तेयमग्निः अन्तस्तं यस्य विश्वं सुरनरगतो भोविगन्धर्वैकेति चित्रं रम्यकेतं त्रिभुवनवंशं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं
पुण्यो वेदं पुण्डरीकायाक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूकृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं चक्रीरकुण्डलं समीरवस्त्रं सरसीरुहेक्षणं सकारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुशिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमं पुदश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतविद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्ताणुर्भूतादिर्निरव्ययः सम्भवो भावनो भर्ता प्रबलः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वरः अनादिविदनो दादा विदाता दातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो हरप्रभुः विश्वकर्मा मनुस्रष्टा स्तविष्टस्तविदो ध्रुवः अग्रायश्वास्वदकृष्णो रोहिदाक्षप्रदर्शनः प्रबोधस्त्रियरुत्ताम पवित्रं मङ्गलं परम् ईशानप्राणदः प्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मनुसूदनः ईश्वरो विक्रमीदन्ति वेदाविक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्म विश्ववेदा प्रजाभवः अगस्संवत्सरो व्यालप्रत्ययसर्वदर्शनः अजसर्वेश्वर सिद्धसिद्धिः सर्वादिगच्छुतः विशाखकिरणेयात्मा सर्वयोगविनिष्कृतः वसुर्वसुमना सत्य समात्मा संविदस्समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो भविष्या भद्रो विश्वयोनिचुषिस्रवाः अमृतशाश्वतस्थाणुर्वरालोको महालभाः सर्वगः सर्वविद्वानुर्विश्वक्षेमो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः चतुरात्मा चतुर्व्यूह चतुर्भुजः राधिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजः अनपो विजयोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनस्प्रांसुरमोदसुनिरुषितः अधीन्द्रसङ्ग्रहः सर्गो लुटात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरगा माधवो मधुः अधीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृतिः अनिर्देशवभु श्रीमान् अमेयात्मा महाधृतिः महेश्वासो महीवर्ता श्रीनिवासः सदाम्बतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्बतिः हरिकृष्णमणो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्दातः सलिमान् स्थिरः अजो दुर्मर्षणशास्ता विष्णुरात्मा सुरारिका गुरुर्गुरुतमो रामः सत्यः सत्यपराक्रमः निमिषो निमिषशक्तिवासस्पतिरुदारती अग्रणी ब्राह्मणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा समृद्धः सम्प्रवर्धनः अगसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुक्तिः सत्कर्ता सत्कृतः साधुर्जन्मुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुः सिद्धार्थ सिद्ध संकल्प सिद्धिः सिद्धिसाधनः वृषाली वृषभो विष्णुर्वृषभर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसादरः सुखदो रुद्रो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपस्य विविष्टप्रकाशनः ओजस्तेजो द्विधर प्रकाशात्मा प्रदापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुं भास्करद्युतिः अमृतांशुद्भवो भानुशशबिन्दुः सुरेश्वरः औषधं जगदसेतुः सत्यधर्मपराक्रमः
भूतभव्य भवन्नाथ पवन पावनो नरः कामः कामकृत्कान्तः कामः कामप्रद प्रभुः युगादिकृत् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्दजित् विष्टो विशिष्टश्रेष्ठ श्रीगण्डीरकुशो वृषः क्रोधकृत्कर्ता विश्वबाहुः महीधरः अच्युतप्रतिरप्राणप्राणतो वासवानुदरः अपामितिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो हरतो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिजनेश्वरः अनुकूलः सदावर्तः पत्नी पद्मनिवेक्षणः पद्मनाभो हरिद्राक्षः पद्मगर्भः शरीरभृत् महद्दिरुदो वृद्धात्मा महाक्षो गरुडध्वजः अदुलशरभो भीमः समयज्ञो हविर्हरिः सर्वरक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरोरोहितो मार्गो वेदुर्दामोदरस्वगः महीधरो महाबाहो वेगवाणविलासनः उद्भवरशोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विहर्ता गमनो गुणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परजीवनस्पष्टः दुष्टः पुष्टः सुभेश्वरः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमहां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणद प्रणवः पृथुः हिरण्यगर्भश्वद्युग्नो व्याप्तो वायुरदोक्षजः ऋदुसुदर्शनकाल परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुप्रमाणं बीजमव्ययम् अर्थो नतो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टोको धर्मयोगो महामगः नक्षत्रदेवी नक्षत्री श्रवणः श्रामः समीकरणः यज्ञनित्यो महेशस्य क्रतुसत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सूक्ष्मः सुघोषः सुवदा सुहृत् मनोहरो धीरक्रोधो वीरभागो विदारणः स्वाहनस्वरसौगाभिनैकात्मानैककर्मकृत् नक्सलोभस्सलोभश्रीरत्नगर्भोदनेश्वरः धर्मपुत्रर्मकृष्णर्षि सदसक्षरमक्षरम् अविज्ञादा सहस्रांशुर्विदाता कृतलक्षणः नमस्तिनेमि सर्वस्य सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेषु देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कवीशो भूरिदक्षिणः सोमभोर्णः सोमः स्फुरुजित्पुरुषोत्तमः विनयोदयसत्यसन्धो दासादसादरामतिः जीवो विनयदासाक्षी विक्रमः अम्बो निधिरनन्दात्मा महोदधिशयोधरः अधो महासस्वाभावो विलाविक्रमोदनः आनन्दोनन्दनन्द सत्यधर्मातिविक्रमः महर्षि कविराचार्य जगदस्विदराध्यक्षो महाश्रीधरसुधाचकृत् महावराहो गोविन्द सुषेण गणकान्तरी भूयो वीरो वहनो बुद्धशत्रकराधरः संघर्षणोत्तुतः अरुणो वारुणो वृक्षपुष्करासो महामनः भगवान् परमानन्दी वनमाली करायुधः आदित्यो ज्योतिरादित्य सहिष्णुतमः सुरन्वाकण्ठ परशुर्दारुणो द्रविणप्रदः दिवसर्वदृग्यासो वाचस्वविरयो त्रिसामासामगस्सावनिर्वाणं प्रेषजं विशत् सन्न्यासकृत्य शान्तो निष्ठासात्विकपरायणम् शुभाङ्गशान्तिदस्रष्टा कुमुदकुवलेशयः गोविन्दो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीवदि श्रीमदामरः श्रीधर श्रीस श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीधर श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छस्वङ्गः सदानन्दो नन्दिर्योगिर्गणेश्वरः विजितात्मा विधेयात्मा सत्तिर्चिन्न संशयः उदीर्णः सर्वतः चक्षुरैश्वरस्विरः भूषयो भूषणो भूरिर्विशोकशोलनासनः अर्चिष्मानञ्चिदपूर्वो विशुद्धात्मा विशोधनः अनिर्गो प्रतिग्रह प्रतिनो निर्विक्रमः आरयेभिर्गा
वीर शौरि शूर जनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिधाकरी कामदेव कामपाल कामी कान्तकृदानमः अनिर्देश्य वपुर्विष्णो वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्रामणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाप्रभो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्ञ महायज्ञो महाकविः सव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णं पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुवेदा वसुप्रदः वसुप्रदो वासुदेवो वसुमनाकविः सत्यधि सत्ता सत्मोदि सत्परायणः सूरसेनो यज्ञशेष सन्निवास सुयामनः भूरावासो वासुदेव सर्वासुविजयो नरः सर्वलोकतो वृत्तो दुर्धरातः विश्वमूर्तिर्महामूर्तिर्दीर्घमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशदाननः एकोनैकसवर्गतिं यतत्फलमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो निर्माणो वरागचन्दनागरी वीरकाविशमशून्यो कृताजीवचरचरः अमानिमानलोहान्यो लोकस्वामी लोकदृक् सुमेधामेधजोधन्य सत्यमेधाधराधरः तेजो विष्णुधर सहस्रप्रदामरः प्रकटोरेत्रो नैकशृङ्गो कदाकृतः चतुर्मुखी चतुर्भानु चतुर्युग चतुर्पदी चतुरात्मा चतुर्भाग चतुर्वेद विदेहवात् समावर्तो निवृत्तात्मा दुर्जयो दुरविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा स्वाहो लोकसारञ्च सुदन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः रत्ननाभ सुलोचनः आर्को वादसन श्रींगी जयेन्द्र सर्वविजयी सुवर्णबिन्दु रक्षोभ्य सर्वभागीश्वरेश्वरः महाप्रतो महापर्तो महाभूरो महानिधि पूरतुन्दरतुन्दपर्जन्य पावनो निलः अमृतासो मृतवहु सर्वज्ञ सर्वतोमुखः सुलभ सुहृद सिद्ध शत्रुजित् शत्रुतापनः नक्रोधो तुम्बरो स्वर्थ चाणूरान्तरिशूदनः सहस्राक्षी सप्तदिव्य सप्तैदा सप्तवाहनः आमूर्तिरणघोषिभ्यो वयनाशनः आजकृतकृतस्थूलो गुणगण्यगुणो महान् आदृतस्वदृतस्वास्य प्राप्तं शोभं शवर्धनः पारमृत्कलितो योगी योगीश सर्वकामदः आश्रमश्रमणः श्रामस्युवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैकादमः अपराधिज सर्वसगो नियन्ता नियमो यमः सर्ववान् सात्विक सत्य सत्य धर्मपरायणः अभिप्राय प्रियापूर्ण प्रियकृत्प्रतिवर्धनः निगाय सकदिज्योति सुरुचिर्बुधबुद्विगुः रविर्विलोचन सूर्य सवितार विलोचनः अनन्तो बुधपुत्रोक्ता सुगतो नैवजो कृतः अनिर्विघ्न सदा मर्षिलोकाधिष्ठानमद्भुतः सनातनः कपिलप्रियः स्वस्ति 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 दक्षिणः आरोग्य कुंडली चक्री विक्रम योगिदशासनः सर्वारिव सर्वधर सिद्धिर सर्वरीकरः अप्रुतपेसलो दक्षो दक्षिण दक्षिणाम्बरः विपत्तमो वीरभय पुण्य श्रवणकीर्तनः उत्तारणो दुष्टुनिगा पुण्यो दुष्स्वप्ननाशनः वीरकारक्षण सनन्दो जीवन प्रलयवस्थितः अनन्तरूपो नन्दश्रीजितमन्युर्भयावहः चतुरश्लोकवीर्यात्मा विदिशो व्याधिशोदिसः अनादिर्भूर्भो लक्ष्मी सुखिरोचिराधरः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पदास प्रजाकरः उद्भवसत्पराचार प्राणदत्प्रणवत्पणः प्रमाणं प्राणनिलय प्राणजीवनः तत्त्वं तत्त्वविदेगात्मा जन्म मृत्युजरादियः भूर्भुवस्वस्वरस्तार सविता प्रपितामहः यज्ञो यज्ञवदेकृत्वा यज्ञवाहनः यज्ञवृद्यज्ञवृद्यज्ञी यज्ञमुद्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादये च आत्मयोनि स्वयं चादो वैगानसामकायनः देवकीनन्दनश्रेष्ठा शिशीशवारासनः
शङ्खबृहन्नगी चक्री शार्ङ्गदङ्गा गदाधरः गदाङ्गपाणि रक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमः इति वनमाली गरीशाली गणगी चक्री चनन्दगी श्रीमान्नारायणो विष्णुर्वासुदेवो नमः वनमाली गरीशाली चङ्गी चक्री चनन्दगी श्रीमान्नारायणो विष्णुर्वासुदेवो निरक्षतु वनमाली गरीशाली चङ्गी चक्री चनन्दगी श्रीमान्नारायणो विष्णुर्वासुदेवो निरक्षतु वासुदेवो निरक्षतु ॐ नमः इति कीर्तनीयस्य केशवस्य महात्मनः नामां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं यैदं श्रृण्या नित्यं यक्षा विपरिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योधन समृद्धस्य शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मवर्गात् देशार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजा चाप्नुयात् प्रजा भक्तिमान्य सतोषाय श्रुतिस्तत्प्रदमानसः सहस्रं वासुदेवस्य नाम्ना वेद प्रकीर्तयेत् यश प्राप्नोति विपुलं यादि प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्नोत्यनुत्तमम् नवयं कृताप्नोति वीर्यं तेजस्य विनिरतिः भवन्यरोगो दुरिमान् परलोकगुणार्पितः रोगात्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् दया मुच्येत वीरस्तु मुच्येदावन्न आपदः पुरुषोत्तमम् सुवर्णाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मध्यो वासुदेव परायणः सर्वभावविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरायादि भयं नैवोपजायते इमां स्तवमनीयान श्रद्धा भक्ति समन्वितः वासुदेवस्य जगत्पते वर्ततेजं कृष्णस्य चराचरम् इंद्रियाणि मनोबुद्धि सर्वं देवो वरं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञेव च सर्वागमानाम् आचारः कथमं परिकल्पते आचारप्रभुर्धर्मो धर्मस्य प्रभुरक्षितः विषयपितरो देवा महाभूतानि जातवः जगन्नारायणोद्भवं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादि कर्म च वेदाशास्त्राणि विज्ञानं एतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं जगद्भूतान्यनेकशः तेनोमान् व्याप्य भूतात्मा भूते विश्वभुवव्येक इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेत्यदि चेत् पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमलं देवं जगतः प्रभुमव्ययं वदन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां राधाभव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन सुर एव न संशय ॐ नमः इति व्यास उवाच वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति उवाच केनोपायेन लघुना विष्णो नाम सहस्रकं पठ्यते पण्डितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो श्रीकृष्णोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमो सनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोर्वागवे
सहस्रनामे पुरुषाय सहस्रदे सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमो नमः इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र भार्गो धनुर्धरः तत्र श्रीविजयो भूतिर्भिवादीर्मतिर्मनः श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय सदुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णा शिथिलाश्च वीरा घोरेषु व्याधिषु वर्तमाना सङ्गीत्य नारायण शब्दमात्रं विमुक्तदुःखासु विनो भवन्तु आर्ता विषण्णा शिथिलाश्च वीरा घोरेषु व्याधिषु वर्तमाना सङ्गीत्य नारायण शब्दमात्रं विमुक्तदुःखासु विनो भवन्तु आर्ता विषण्णा शिथिलाश्च वीरा घोरेषु व्याधिषु वर्तमाना